अतः विवेकधैर्य आश्रय। विवेकधैर्य सततं रक्षणीये तथाश्रयः। विवेकस्तु हरिः सर्व निजेच्छातः करिष्यति। प्रार्थिते वा ततः किं स्यात् स्वाम्यभिप्राय संशयात्। सर्वत्र तस्य सर्वं हि सर्वसामर्थ्यमेव च। अभिमानश्च संत्याजय स्वाम्यधीनत्वभावनात्। विशेषतश्चेदाज्ञा स्यादन्तःकरणगोचरः। तदा विशेषगत्यादि भाव्यं भिन्नं तु दैहिकात्। आपद्गत्यातिकार्येषु हठस्त्याज्यश्च सर्वथा। अनाग्रहश्च सर्वत्र धर्माधर्माग्रदर्शनं। विवेकोऽयं समाख्यातौ धैर्यं तु विनिरूप्यते। त्रिदुःखसहनं धैर्यमामृतेः सर्वतः सदा। तक्रवद देहवद भाव्यं जडवद गोपभार्यवत्। प्रतीकारो यच्छातः सिद्धश्चौन्नग्रही भवेत्। भार्यादिना तथान्येषामसतश्चाक्रमं सहेत्। स्वयमिन्द्रियकार्याणि कायवाङ्मनसा त्यजेत्। अशूरेणापि कर्तव्यं स्वस्यासामर्थ्यभावनात्। अशक्ये हरिरेवास्ति सर्वमाश्रयतो भवेत्। एतत् सहनमात्रोक्तमाश्रयतो निरूप्यते। ऐहिके पारलौके च सर्वथा शरणं हरिः। दुःखहानौ तथा पाये भाये कामाद्यपूरणे। भक्तद्रोहे भक्त्यभावे भक्त्यैश्चातिक्रमे कृते। अशक्ये वा सुशक्ये वा सर्वथा शरणं हरिः। अहङ्कारकृतैश्चैव पोष्यपोषणरक्षणे। पोष्यातिक्रमणैश्चैव तथान्ते वास्यतिक्रमे। अलौकिकः मनः सिद्धौ सर्वार्थे शरणं हरि। एवं चित्ते सदा भाव्यं वाचा च परिकीर्तयेत्। अनयस्य भजनं तत्र स्वतो गमनमेव च। प्रार्थनाकार्यमात्रेऽपि ततोऽन्यत्र विवर्जयेत्। अविश्वासो न कर्तव्यः सर्वथा बाधकस्तुतः। ब्रह्मास्त्रचातकौ भाव्यौ प्राप्तं सेवेत निर्ममः। यथा कथं चित्तकार्याणि कुर्यादुच्चावचान्यपि। किं वा प्रोक्तेन बहुना शरणं भावयेद्विरम्। एवमाश्रयणं प्रोक्तं सर्वेषां सर्वदा हितं। कलौ भक्त्यादिमार्गा हि दुस्साध्या इति मे मितिः। इति श्रीमद्वल्लभाचार्य प्रकटितो विवेकधैर्य आश्रयः सम्पूर्णम्। विवेकधैर्य सततं रक्षणीये तथाश्रयः। विवेकस्तु हरिः सर्व निजेच्छातः करिष्यति। प्रार्थिते वा ततः किं स्यात् स्वाम्यभिप्राय संशयात्। सर्वत्र तस्य सर्वं हि सर्वसामर्थ्यमेव च। अभिमानश्च संत्याजय स्वाम्यधीनत्वभावनात्। विशेषतश्चेदाज्ञा स्यादन्तःकरणगोचरः। तदा विशेषगत्यादि भाव्यं भिन्नं तु दैहिकात्। आपद्गत्यातिकार्येषु हठस्त्याज्यश्च सर्वथा। अनाग्रहश्च सर्वत्र धर्माधर्माग्रदर्शनं। विवेकोऽयं समाख्यातौ धैर्यं तु विनिरूप्यते। त्रिदुःखसहनं धैर्यमामृतेः सर्वतः सदा। तक्रवद देहवद भाव्यं जडवद गोपभार्यवत्। प्रतीकारो यच्छातः सिद्धश्चौन्नग्रही भवेत्। भार्यादिना तथान्येषामसतश्चाक्रमं सहेत्। स्वयमिन्द्रियकार्याणि कायवाङ्मनसा त्यजेत्। अशूरेणापि कर्तव्यं स्वस्यासामर्थ्यभावनात्। अशक्ये हरिरेवास्ति सर्वमाश्रयतो भवेत्। एतत् सहनमात्रोक्तमाश्रयतो
माश्रयतो निरूप्यते। ऐहिके पारलौके च सर्वथा शरणं हरिः। दुःखहानौ तथा पाये भाये कामाद्यपूरणे। भक्तद्रोहे भक्त्यभावे भक्त्यैश्चातिक्रमे कृते। अशक्ये वा सुशक्ये वा सर्वथा शरणं हरिः। अहङ्कारकृतैश्चैव पोष्यपोषणरक्षणे। पोष्यातिक्रमणैश्चैव तथान्ते वास्यतिक्रमे। अलौकिकः मनः सिद्धौ सर्वार्थे शरणं हरि। एवं चित्ते सदा भाव्यं वाचा च परिकीर्तयेत्। अनयस्य भजनं तत्र स्वतो गमनमेव च। प्रार्थनाकार्यमात्रेऽपि ततोऽन्यत्र विवर्जयेत्। अविश्वासो न कर्तव्यः सर्वथा बाधकस्तुतः। ब्रह्मास्त्रचातकौ भाव्यौ प्राप्तं सेवेत निर्ममः। यथा कथं चित्तकार्याणि कुर्यादुच्चावचान्यपि। किं वा प्रोक्तेन बहुना शरणं भावयेद्विरम्। एवमाश्रयणं प्रोक्तं सर्वेषां सर्वदा हितं। कलौ भक्त्यादिमार्गा हि दुस्साध्या इति मे मितिः। इति श्रीमद्वल्लभाचार्य प्रकटितो विवेकधैर्य आश्रयः सम्पूर्णम्। विवेकधैर्य सततं रक्षणीये तथाश्रयः। विवेकस्तु हरिः सर्व निजेच्छातः करिष्यति। प्रार्थिते वा ततः किं स्यात् स्वाम्यभिप्राय संशयात्। सर्वत्र तस्य सर्वं हि सर्वसामर्थ्यमेव च। अभिमानश्च संत्याजय स्वाम्यधीनत्वभावनात्। विशेषतश्चेदाज्ञास्या दन्तःकरणगोचरः। तदा विशेषगत्यादि भाव्यं भिन्नं तु दैहिकात्। आपद्गत्यातिकार्येषु हठस्त्याज्यश्च सर्वथा। अनाग्रहश्च सर्वत्र धर्माधर्माग्रदर्शनं। विवेकोऽयं समाख्यातौ धैर्यं तु विनिरूप्यते। त्रिदुःखसहनं धैर्यमामृतेः सर्वतः सदा। तक्रवद देहवद भाव्यं जडवद गोपभार्यवत्। प्रतीकारो यच्छातः सिद्धश्चौन्नाग्रही भवेत्। भार्यादिना तथान्येषा मसतश्चाक्रमं सहेत्। स्वयमिन्द्रियकार्याणि कायवाङ्मनसा त्यजेत्। अशूरेणापि कर्तव्यं स्वस्यासामर्थ्यभावनात्। अशक्ये हरिरेवास्ति सर्वमाश्रयतो भवेत्। एतत् सहनमात्रोक्तमाश्रयतो निरूप्यते। ऐहिके पारलौके च सर्वथा शरणं हरिः। दुःखहानौ तथा पाये भाये कामाद्यपूरणे। भक्तद्रोहे भक्त्यभावे भक्त्यैश्चातिक्रमे कृते। अशक्ये वा सुशक्ये वा सर्वथा शरणं हरिः। अहङ्कारकृतैश्चैव पोष्यपोषणरक्षणे। पोष्यातिक्रमणैश्चैव तथान्ते वास्यतिक्रमे। अलौकिकः मनः सिद्धौ सर्वार्थे शरणं हरि। एवं चित्ते सदा भाव्यं वाचा च परिकीर्तयेत्। अनयस्य भजनं तत्र स्वतो गमनमेव च। प्रार्थनाकार्यमात्रेऽपि ततोऽन्यत्र विवर्जयेत्। अविश्वासो न कर्तव्यः सर्वथा बाधकस्तुतः। ब्रह्मास्त्रचातकौ भाव्यौ प्राप्तं सेवेत निर्ममः। यथा कथं चित्तकार्याणि कुर्यादुच्चावचान्यपि। किं वा प्रोक्तेन बहुना शरणं भावयेद्विरम्। एवमाश्रयणं प्रोक्तं सर्वेषां सर्वदा हितं। कलौ भक्त्यादिमार्गा हि दुस्साध्या इति मे मितिः। इति श्रीमद्वल्लभाचार्य प्रकटितो विवेकधैर्य आश्रयः सम्पूर्णम्। विवेकधैर्य सततं रक्षणीये तथाश्रयः। विवेकस्तु हरिः सर्व
निजेच्छातः करिष्यति प्रार्थिते वा ततः किं स्यात् स्वाम्यभिप्रायसंशयात् सर्वत्र तस्य सर्वं हि सर्वसामर्थ्यमेव च अभिमानश्च संत्याजय स्वाम्यधीनत्वभावनात् विशेषतश्चिदाज्ञास्यादन्तःकरणगोचरः तदा विशेषगत्यादि भाव्यं भिन्नं तु दैहिकात् आपद्गत्यातिकार्येषु हठस्त्याज्यश्च सर्वथा अनाग्रहश्च सर्वत्र धर्माधर्माग्रदर्शनं विवेकोऽयं समाख्यातौ धैर्यं तु विनिरूप्यते त्रिदुःखसहनं धैर्यमामृतेः सर्वतः सदा तक्रवद देहवद भाव्यं जडवद गोपभार्यवत् प्रतीकारो यच्छातः सिद्धश्चौन्नाग्रही भवेत् भार्यादिना तथान्येषा मसतश्चाक्रमं सहेत् स्वयमिन्द्रियकार्याणि कायवाङ्मनसा त्यजेत् अशूरेणापि कर्तव्यं स्वस्यासामर्थ्यभावनात् अशक्ये हरिरेवास्ति सर्वमाश्रयतो भवेत् एतत् सहनमात्रोक्तमाश्रयतो निरूप्यते ऐहिके पारलौके च सर्वथा शरणं हरिः दुःखहानौ तथा पाये भाये कामाद्यपूरणे भक्तद्रोहे भक्त्यभावे भक्त्यैश्चातिक्रमे कृते अशक्ये वा सुशक्ये वा सर्वथा शरणं हरिः अहङ्कारकृतैश्चैव पोष्यपोषणरक्षणे पोष्यातिक्रमणैश्चैव तथान्ते वास्यतिक्रमे अलौकिकः मनः सिद्धौ सर्वार्थे शरणं हरि एवं चित्ते सदा भाव्यं वाचा च परिकीर्तयेत् अनयस्य भजनं तत्र स्वतो गमनमेव च प्रार्थनाकार्यमात्रेऽपि ततोऽन्यत्र विवर्जयेत् अविश्वासो न कर्तव्यः सर्वथा बाधकस्तुतः ब्रह्मास्त्रचातकौ भाव्यौ प्राप्तं सेवेत निर्मम यथा कथं चित्तकार्याणि कुर्यादुच्चावचान्यपि किं वा प्रोक्तेन बहुना शरणं भावयेद्विरम् एवमाश्रयणं प्रोक्तं सर्वेषां सर्वदा हितं कलौ भक्त्यादिमार्गा हि दुस्साध्या इति मे मितिः इति श्रीमद्वल्लभाचार्य प्रकटितो विवेकधैर्य आश्रयः सम्पूर्णम् विवेकधैर्य सततं रक्षणीये तथाश्रयः विवेकस्तु हरिः सर्व निजेच्छातः करिष्यति प्रार्थिते वा ततः किं स्यात् स्वाम्यभिप्रायसंशयात् सर्वत्र तस्य सर्वं हि सर्वसामर्थ्यमेव च अभिमानश्च संत्याजय स्वाम्यधीनत्वभावनात् विशेषतश्चिदाज्ञास्यादन्तःकरणगोचरः तदा विशेषगत्यादि भाव्यं भिन्नं तु दैहिकात् आपद्गत्यातिकार्येषु हठस्त्याज्यश्च सर्वथा अनाग्रहश्च सर्वत्र धर्माधर्माग्रदर्शनं विवेकोऽयं समाख्यातौ धैर्यं तु विनिरूप्यते त्रिदुःखसहनं धैर्यमामृतेः सर्वतः सदा तक्रवद देहवद भाव्यं जडवद गोपभार्यवत् प्रतीकारो यच्छातः सिद्धश्चौन्नाग्रही भवेत् भार्यादिना तथान्येषा मसतश्चाक्रमं सहेत् स्वयमिन्द्रियकार्याणि कायवाङ्मनसा त्यजेत् अशूरेणापि कर्तव्यं स्वस्यासामर्थ्यभावनात् अशक्ये हरिरेवास्ति सर्वमाश्रयतो भवेत् एतत् सहनमात्रोक्तमाश्रयतो निरूप्यते ऐहिके पारलौके च सर्वथा शरणं हरिः दुःखहानौ तथा पाये भाये कामाद्यपूरणे
भक्तद्रोहे भक्त्यभावे भक्त्यैश्चातिक्रमे कृते अशक्ये वा सर्वथा शरणं हरिः अहङ्कारकृतैश्चैव पोष्यपोषणरक्षणे पोष्यातिक्रमणैश्चैव तथान्ते वास्यति क्रमे अलौकिकः मनः सिद्धौ सर्वार्थे शरणं हरि एवं चित्ते सदा भाव्यं वाचा च परिकीर्तयेत् अनयस्य भजनं तत्र स्वतो गमनमेव च प्रार्थनाकार्यमात्रेऽपि ततोऽन्यत्र विवर्जयेत् अविश्वासो न कर्तव्यः सर्वथा बाधकस्तुतः ब्रह्मास्त्रचातकौ भाव्यौ प्राप्तं सेवेत निर्मम यथा कथं चित्तकार्याणि कुर्यादुच्चावचान्यपि किं वा प्रोक्तेन बहुना शरणं भावयेद्विरम् एवमाश्रयणं प्रोक्तं सर्वेषां सर्वदा हितं कलौ भक्त्यादिमार्गा हि दुस्साध्या इति मे मितिः इति श्रीमद्वल्लभाचार्य प्रकटितो विवेकधैर्य आश्रयः सम्पूर्णम्। विवेकधैर्य सततं रक्षणीये तथाश्रयः विवेकस्तु हरिः सर्व निजेच्छातः करिष्यति प्रार्थिते वा ततः किं स्यात् स्वाम्यभिप्राय संशयात् सर्वत्र तस्य सर्वं हि सर्वसामर्थ्यमेव च अभिमानश्च संत्याजय स्वाम्यधीनत्वभावनात् विशेषतश्चेदाज्ञास्या दन्तःकरणगोचरः तदा विशेषगत्यादि भाव्यं भिन्नं तु दैहिकात् आपद्गत्यातिकार्येषु हठस्त्याज्यश्च सर्वथा अनाग्रहश्च सर्वत्र धर्माधर्माग्रदर्शनं विवेकोऽयं समाख्यातौ धैर्यं तु विनिरूप्यते त्रिदुःखसहनं धैर्य मामृतेः सर्वतः सदा तक्रवद देहवद भाव्यं जडवद गोपभार्यवत् प्रतीकारो यच्छातः सिद्धश्चौन्नाग्रही भवेत् भार्यादिना तथान्येषा मसतश्चाक्रमं सहेत् स्वयमिन्द्रियकार्याणि कायवाङ्मनसा त्यजेत् अशूरेणापि कर्तव्यं स्वस्य सामर्थ्यभावनात् अशक्ये हरिरेवास्ति सर्वमाश्रयतो भवेत् एतत् सहनमात्रोक्तमाश्रयतो निरूप्यते ऐहिके पारलौके च सर्वथा शरणं हरिः दुःखहानौ तथा पाये भाये कामाद्यपूरणे भक्तद्रोहे भक्त्यभावे भक्त्यैश्चातिक्रमे कृते अशक्ये वा सुशक्ये वा सर्वथा शरणं हरिः अहङ्कारकृतैश्चैव पोष्यपोषणरक्षणे पोष्यातिक्रमणैश्चैव तथान्ते वास्यति क्रमे अलौकिकः मनः सिद्धौ सर्वार्थे शरणं हरि एवं चित्ते सदा भाव्यं वाचा च परिकीर्तयेत् अनयस्य भजनं तत्र स्वतो गमनमेव च प्रार्थनाकार्यमात्रेऽपि ततोऽन्यत्र विवर्जयेत् अविश्वासो न कर्तव्यः सर्वथा बाधकस्तुतः ब्रह्मास्त्रचातकौ भाव्यौ प्राप्तं सेवेत निर्मम यथा कथं चित्तकार्याणि कुर्यादुच्चावचान्यपि किं वा प्रोक्तेन बहुना शरणं भावयेद्विरम् एवमाश्रयणं प्रोक्तं सर्वेषां सर्वदा हितं कलौ भक्त्यादिमार्गा हि दुस्साध्या इति मे मितिः इति श्रीमद्वल्लभाचार्य प्रकटितो विवेकधैर्य आश्रयः सम्पूर्णम्। विवेकधैर्य सततं रक्षणीये तथाश्रयः विवेकस्तु हरिः सर्व निजेच्छातः करिष्यति प्रार्थिते वा ततः किं स्यात् स्वाम्यभिप्राय संशयात् सर्वत्र तस्य सर्वं हि सर्वसामर्थ्यमेव च
अभिमानश्च सन्त्याजय स्वाम्यधीनत्वभावनात् विशेषतश्चेदाज्ञास्यादन्तःकरणगोचरः तदा विशेषगत्यादि भाव्यं भिन्नं तु दैहिकात् आपद्गत्यातिकार्येषु हठस्त्याज्यश्च सर्वथा अनाग्रहश्च सर्वत्र धर्माधर्माग्रदर्शनं विवेकोऽयं समाख्यातौ धैर्यं तु विनिरूप्यते त्रिदुःखसहनं धैर्यमामृतेः सर्वतः सदा तक्रवद देहवद भाव्यं जडवद गोपभार्यवत् प्रतीकारो यच्छातः सिद्धश्चौन्नाग्रही भवेत् भार्यादिना तथान्येषामसतश्चाक्रमं सहेत् स्वयमिन्द्रियकार्याणि कायवाङ्मनसा त्यजेत् अशूरेणापि कर्तव्यं स्वस्यासामर्थ्यभावनात् अशक्ये हरिरेवास्ति सर्वमाश्रयतो भवेत् एतत् सहनमात्रोक्तमाश्रयतो निरूप्यते ऐहिके पारलौके च सर्वथा शरणं हरिः दुःखहानौ तथा पाये भाये कामाद्यपूरणे भक्तद्रोहे भक्त्यभावे भक्त्यैश्चातिक्रमे कृते अशक्ये वा सुशक्ये वा सर्वथा शरणं हरिः अहङ्कारकृतैश्चैव पोष्यपोषणरक्षणे पोष्यातिक्रमणैश्चैव तथान्ते वास्यतिक्रमे अलौकिकः मनः सिद्धौ सर्वार्थे शरणं हरि एवं चित्ते सदा भाव्यं वाचा च परिकीर्तयेत् अनायस्य भजनं तत्र स्वतो गमनमेव च प्रार्थनाकार्यमात्रेऽपि ततोऽन्यत्र विवर्जयेत् अविश्वासो न कर्तव्यः सर्वथा बाधकस्तुतः ब्रह्मास्त्रचातकौ भाव्यौ प्राप्तं सेवेत निर्मम यथा कथं चित्तकार्याणि कुर्यादुच्चावचान्यपि किं वा प्रोक्तेन बहुना शरणं भावयेद्विरम् एवमाश्रयणं प्रोक्तं सर्वेषां सर्वदा हितं कलौ भक्त्यादिमार्गा हि दुस्साध्या इति मे मितिः इति श्रीमद्वल्लभाचार्य प्रकटितो विवेकधैर्य आश्रयः सम्पूर्णम् विवेकधैर्य सततं रक्षणीये तथाश्रयः विवेकस्तु हरिः सर्व निजेच्छातः करिष्यति प्रार्थिते वा ततः किं स्यात् स्वाम्यभिप्राय संशयात् सर्वत्र तस्य सर्वं हि सर्वसामर्थ्यमेव च अभिमानश्च सन्त्याजय स्वाम्यधीनत्वभावनात् विशेषतश्चेदाज्ञास्यादन्तःकरणगोचरः तदा विशेषगत्यादि भाव्यं भिन्नं तु दैहिकात् आपद्गत्यातिकार्येषु हठस्त्याज्यश्च सर्वथा अनाग्रहश्च सर्वत्र धर्माधर्माग्रदर्शनं विवेकोऽयं समाख्यातौ धैर्यं तु विनिरूप्यते त्रिदुःखसहनं धैर्यमामृतेः सर्वतः सदा तक्रवद देहवद भाव्यं जडवद गोपभार्यवत् प्रतीकारो यच्छातः सिद्धश्चौन्नाग्रही भवेत् भार्यादिना तथान्येषामसतश्चाक्रमं सहेत् स्वयमिन्द्रियकार्याणि कायवाङ्मनसा त्यजेत् अशूरेणापि कर्तव्यं स्वस्यासामर्थ्यभावनात् अशक्ये हरिरेवास्ति सर्वमाश्रयतो भवेत् एतत् सहनमात्रोक्तमाश्रयतो निरूप्यते ऐहिके पारलौके च सर्वथा शरणं हरिः दुःखहानौ तथा पाये भाये कामाद्यपूरणे भक्तद्रोहे भक्त्यभावे भक्त्यैश्चातिक्रमे कृते अशक्ये वा सुशक्ये वा सर्वथा शरणं हरिः अहङ्कारकृतैश्चैव
पोष्यपोषणरक्षणे पोष्यातिक्रमणैश्चैव तथान्ते वास्यति क्रमे अलौकिकः मनः सिद्धौ सर्वार्थे शरणं हरि एवं चित्ते सदा भाव्यं वाचा च परिकीर्तयेत् अनायस्य भजनं तत्र स्वतो गमनमेव च प्रार्थनाकार्यमात्रेऽपि ततोऽन्यत्र विवर्जयेत् अविश्वासो न कर्तव्यः सर्वथा बाधकस्तुतः ब्रह्मास्त्रचातकौ भाव्यौ प्राप्तं सेवेत निर्मम यथा कथं चित्तकार्याणि कुर्यादुच्चावचान्यपि किं वा प्रोक्तेन बहुना शरणं भावयेद्विरम् एवमाश्रयणं प्रोक्तं सर्वेषां सर्वदा हितं कलौ भक्त्यादिमार्गा हि दुस्साध्या इति मे मितिः इति श्रीमद्वल्लभाचार्य प्रकटितो विवेकधैर्य आश्रयः सम्पूर्णम्। विवेकधैर्य सततं रक्षणीये तथाश्रयः विवेकस्तु हरिः सर्व निजेच्छातः करिष्यति प्रार्थिते वा ततः किं स्यात् स्वाम्यभिप्राय संशयात् सर्वत्र तस्य सर्वं हि सर्वसामर्थ्यमेव च अभिमानश्च संत्याजय स्वाम्यधीनत्वभावनात् विशेषतश्चेदाज्ञास्या दन्तःकरणगोचरः तदा विशेषगत्यादि भाव्यं भिन्नं तु दैहिकात् आपद्गत्यातिकार्येषु हठस्त्याज्यश्च सर्वथा अनाग्रहश्च सर्वत्र धर्माधर्माग्रदर्शनं विवेकोऽयं समाख्यातौ धैर्यं तु विनिरूप्यते त्रिदुःखसहनं धैर्य मामृतेः सर्वतः सदा तक्रवद देहवद भाव्यं जडवद गोपभार्यवत् प्रतीकारो यच्छातः सिद्धश्चौन्नाग्रही भवेत् भार्यादिना तथा अन्येषा मसतश्चाक्रमं सहेत् स्वयमिन्द्रियकार्याणि कायवाङ्मनसा त्यजेत् अशूरेणापि कर्तव्यं स्वस्या सामर्थ्यभावनात् अशक्ये हरिरेवास्ति सर्वमाश्रयतो भवेत् एतत् सहनमात्रोक्तमाश्रयतो निरूप्यते ऐहिके पारलौके च सर्वथा शरणं हरिः दुःखहानौ तथा पाये भाये कामाद्यपूरणे भक्तद्रोहे भक्त्यभावे भक्त्यैश्चातिक्रमे कृते अशक्ये वा सुशक्ये वा सर्वथा शरणं हरिः अहङ्कारकृतैश्चैव पोष्यपोषणरक्षणे पोष्यातिक्रमणैश्चैव तथान्ते वास्यति क्रमे अलौकिकः मनः सिद्धौ सर्वार्थे शरणं हरि एवं चित्ते सदा भाव्यं वाचा च परिकीर्तयेत् अनायस्य भजनं तत्र स्वतो गमनमेव च प्रार्थनाकार्यमात्रेऽपि ततोऽन्यत्र विवर्जयेत् अविश्वासो न कर्तव्यः सर्वथा बाधकस्तुतः ब्रह्मास्त्रचातकौ भाव्यौ प्राप्तं सेवेत निर्मम यथा कथं चित्तकार्याणि कुर्यादुच्चावचान्यपि किं वा प्रोक्तेन बहुना शरणं भावयेद्विरम् एवमाश्रयणं प्रोक्तं सर्वेषां सर्वदा हितं कलौ भक्त्यादिमार्गा हि दुस्साध्या इति मे मितिः इति श्रीमद्वल्लभाचार्य प्रकटितो विवेकधैर्य आश्रयः सम्पूर्णम्। विवेकधैर्य सततं रक्षणीये तथाश्रयः विवेकस्तु हरिः सर्व निजेच्छातः करिष्यति प्रार्थिते वा ततः किं स्यात् स्वाम्यभिप्राय संशयात् सर्वत्र तस्य सर्वं हि सर्वसामर्थ्यमेव च अभिमानश्च संत्याजय स्वाम्यधीनत्वभावनात् विशेषतश्चेदाज्ञास्या दन्तःकरणगोचरः तदा विशेषगत्यादि
भाव्यं भिन्नं तु दैहिकात् आपद्गत्यातिकार्येषु हठस्त्याज्यश्च सर्वथा अनाग्रहश्च सर्वत्र धर्माधर्माग्रदर्शनं विवेकोऽयं समाख्यातौ धैर्यं तु विनिरूप्यते त्रिदुःखसहनं धैर्यमामृतेः सर्वतः सदा तक्रवद देहवद भाव्यं जडवद गोपभार्यवत् प्रतीकारो यच्छातः सिद्धश्चौन्नाग्रही भवेत् भार्यादिना तथान्येषा मसतश्चाक्रमं सहेत् स्वयमिन्द्रियकार्याणि कायवाङ्मनसा त्यजेत् अशूरेणापि कर्तव्यं स्वस्य सामर्थ्यभावनात् अशक्ये हरिरेवास्ति सर्वमाश्रयतो भवेत् एतत् सहनमात्रोक्तमाश्रयतो निरूप्यते ऐहिके पारलौके च सर्वथा शरणं हरिः दुःखहानौ तथा पाये भाये कामाद्यपूरणे भक्तद्रोहे भक्त्यभावे भक्त्यैश्चातिक्रमे कृते अशक्ये वा सुशक्ये वा सर्वथा शरणं हरिः अहङ्कारकृतैश्चैव पोष्यपोषणरक्षणे पोष्यातिक्रमणैश्चैव तथान्ते वास्यतिक्रमे अलौकिकः मनः सिद्धौ सर्वार्थे शरणं हरि एवं चित्ते सदा भाव्यं वाचा च परिकीर्तयेत् अनयस्य भजनं तत्र स्वतो गमनमेव च प्रार्थनाकार्यमात्रेऽपि ततोऽन्यत्र विवर्जयेत् अविश्वासो न कर्तव्यः सर्वथा बाधकस्तुतः ब्रह्मास्त्रचातकौ भाव्यौ प्राप्तं सेवेत निर्मम यथा कथं चित्तकार्याणि कुर्यादुच्चावचान्यपि किं वा प्रोक्तेन बहुना शरणं भावयेद्विरम् एवमाश्रयणं प्रोक्तं सर्वेषां सर्वदा हितं कलौ भक्त्यादिमार्गा हि दुस्साध्या इति मे मितिः इति श्रीमद्वल्लभाचार्य प्रकटितो विवेकधैर्य आश्रयः सम्पूर्णम् विवेकधैर्य सततं रक्षणीये तथाश्रयः विवेकस्तु हरिः सर्व निजेच्छातः करिष्यति प्रार्थिते वा ततः किं स्यात् स्वाम्यभिप्राय संशयात् सर्वत्र तस्य सर्वं हि सर्वसामर्थ्यमेव च अभिमानश्च संत्याजय स्वाम्यधीनत्वभावनात् विशेषतश्चेदाज्ञास्या दन्तःकरणगोचरः तदा विशेषगत्यादि भाव्यं भिन्नं तु दैहिकात् आपद्गत्यातिकार्येषु हठस्त्याज्यश्च सर्वथा अनाग्रहश्च सर्वत्र धर्माधर्माग्रदर्शनं विवेकोऽयं समाख्यातौ धैर्यं तु विनिरूप्यते त्रिदुःखसहनं धैर्यमामृतेः सर्वतः सदा तक्रवद देहवद भाव्यं जडवद गोपभार्यवत् प्रतीकारो यच्छातः सिद्धश्चौन्नाग्रही भवेत् भार्यादिना तथान्येषा मसतश्चाक्रमं सहेत् स्वयमिन्द्रियकार्याणि कायवाङ्मनसा त्यजेत् अशूरेणापि कर्तव्यं स्वस्य सामर्थ्यभावनात् अशक्ये हरिरेवास्ति सर्वमाश्रयतो भवेत् एतत् सहनमात्रोक्तमाश्रयतो निरूप्यते ऐहिके पारलौके च सर्वथा शरणं हरिः दुःखहानौ तथा पाये भाये कामाद्यपूरणे भक्तद्रोहे भक्त्यभावे भक्त्यैश्चातिक्रमे कृते अशक्ये वा सुशक्ये वा सर्वथा शरणं हरिः अहङ्कारकृतैश्चैव पोष्यपोषणरक्षणे पोष्यातिक्रमणैश्चैव तथान्ते वास्यतिक्रमे अलौकिकः मनः सिद्धौ सर्वार्थे शरणं हरि
एवं चित्ते सदा भाव्यं वाचा च परिकीर्तयेत् अनयस्य भजनं तत्र स्वतो गमनमेव च प्रार्थनाकार्यमात्रेऽपि ततोऽन्यत्र विवर्जयेत् अविश्वासो न कर्तव्यः सर्वथा बाधकस्तुतः ब्रह्मास्त्रचातकौ भाव्यो प्राप्तं सेवेत निर्मम यथा कथं चित्तकार्याणि कुर्यादुच्चावचान्यपि किं वा प्रोक्तेन बहुना शरणं भावयेद्विरम् एवमाश्रयणं प्रोक्तं सर्वेषां सर्वदा हितं कलौ भक्त्यादिमार्गा हि दुस्साध्या इति मे मितिः इति श्रीमद्वल्लभाचार्य प्रकटितो विवेकधैर्य आश्रयः सम्पूर्णम्।